यद्दूरं यद्दुराराध्यं यच्च दूरे व्यवस्थितं तत्सर्वं तपसा साध्यं तपो हि दुरतिक्रमम्। सकलमपि संकल्पितं तपसा साधयन्तः समीक्षकाः वार्तावल्याः पुनरपि नूतने अंके भवतां समीक्षामपि सस्वागतं समभिवन्दनम्। अहमस्मि लता वशिष्ठः। श्रमशीलयुताः वार्तावली समीक्षकाः मत्पक्षतः अपि स्वीकुर्वन्तु अभिवादनपरं स्वागतम्। अहमस्मि अत्र उपस्थितः गवीशद्विवेदी। दर्शकाः जानन्ति एव भवन्तः यत् प्रतिसप्ताहं प्रसार्यमाणः वार्तावली कार्यक्रमः ससंस्कृतं संस्कृतमाहात्म्यं सकले अपि संसारे प्रकाशयति। वार्तावल्यां संस्कृतेन प्रसार्यमाणेषु प्रभागेषु सुभाषितादिप्रस्तुतयः साम्प्रतिके समये अपि समाचरणीयं संस्कृतगतं सारतत्वं प्रकाशयन्ति। समुचितं। तर्हि साम्प्रतं वार्तावली कार्यक्रमस्य समारम्भं कुर्वन्तः सदाचार महत्वख्यापकं सुभाषितम् एव प्रस्तुमः। आचारः प्रथमो धर्मः इत्येतद्विदुषां वचः तस्माद्रक्षेत् सदाचारं प्राणेभ्योऽपि विशेषतः। विद्वानों के अनुसार दूसरों के प्रति अच्छा आचरण करना मनुष्य का प्रथम धर्म और कर्तव्य है। इसलिए व्यक्ति को अपने प्राणों से भी अधिक अपने सदाचार की रक्षा करनी चाहिए। According to wise and virtuous, good conduct towards others is foremost duty and religion. Therefore, a person should protect his good conduct even more than his own life. आचार परिचायकानि सदाचारख्यापकानि एतादृशानि सुभाषितानि मानवान् सदैव सदाचारार्थं सम्प्रेरयन्ति। अथ सदाचाराय सम्प्रेरितः श्रमशीलयुतः एव मानवः विविधान् उत्कर्षता प्रकाशकान् क्रियाकलापान् समाचरति। एतेषाम् एव साधितानां क्रियाकलापानां परिणामपुरस्सरं कश्चन परिवारः, समाजः, देशः वा विकासगतिं प्राप्नोति। एतानेव विकासगतिख्यापकान् महत्वपूर्णान् जागतिकान् मानवसाधितान् क्रियाकलापान् संकलय्य वयं वार्तावल्याः प्रवाहि वार्ता प्रभागे प्रस्तुमः। इह सन्ति सप्ताहाभ्यन्तरे प्रवृत्ताः वार्ताः प्रवाहिस्वरेण। बिहार विधानसभा निर्वाचन परिणामे एनडीए इत्येतया संयुत्या प्रचण्डं बहुमतम् अवाप्तम्। भाजपा इत्येतत् सर्वतः बृहद्दलं तत्र जातम्। भाजपा इत्येतस्य मुख्यालये स्वीय सम्बोधने प्रधानमन्त्री मोदी उक्तवान् यत् प्रचण्डजयं प्रदाय बिहारस्य जनतया अद्भुतं प्रदर्शनं विहितम्। 7 राज्यानाम् 8 आसनेषु जातीय उपनिर्वाचनक्रमे दलानां विजयदृष्ट्या मिश्रितप्रकृतिकाः परिणामाः आप्ताः। भाजपा कांग्रेस इत्येताभ्यां दलाभ्यां 2 आसने जिते। जेएमएम, पीडीपी, मिजो नेशनल फ्रंट, आप इत्येतानि दलानि एकैकासने विजयम् अवाप्नुवन्। प्रधानमन्त्री नरेन्द्र मोदी भूटानदेशस्य चतुर्थराज्यस्य जिग्मे सिंगे वांगचुक इत्येतस्य 70तमीं जन्मजयन्तीम् आलक्ष्य आयोजिते समारोहे सम्मिलितः अभवत्। प्रधानमन्त्री नरेन्द्र मोदी भूटानदेशस्य प्रधानमन्त्रिणा समं मेलनं कृतवान्। तावत् प्रधानमन्त्री वैश्विक शान्ति प्रार्थना महोत्सवे अपि भागं गृहीतवान्। राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या अफ्रीका महाद्वीपीय देशानां यात्राकाले अंगोलादेशस्य लुआण्डा नगरे नेशनल असेम्बली इत्यत्र सम्बोधनं समाचरितवती। तदनु अंगोलादेशस्य सफलां यात्रां सम्पाद्य बोत्स्वाना देशस्य राष्ट्रपतिना डुमा बोको इत्येतेन सम्मेलनं कृत्वा द्विपक्षीयानेकेषु सन्धिपत्रेषु हस्ताक्षरमपि कृतवती। नवदिल्लीस्थिते भारतमण्डपम् इत्यत्र 44तमम् अन्ताराष्ट्रियं वाणिज्यमेलकं समारब्धम्। केन्द्रीय वाणिज्योद्योग राज्यमन्त्रिणा एतस्य मेलकस्य औपचारिकम् उद्घाटनं विहितम्। नवम्बर मासस्य 27 दिनाङ्कं यावत् समायोजयिष्यमाणस्य एतस्य व्यापारमेलकस्य विषयः अस्ति एकं भारतं श्रेष्ठं भारतमिति। विदेशमन्त्री डॉ एस जयशंकर कनाडादेशे आयोजितायां G7 इत्येतेन समूहेन सम्बद्धानां विदेशमन्त्रिणां मन्त्रणायां सहभागितां कृतवान्। एतस्याः मन्त्रणायाः पृथक् विदेशमन्त्री तत्र यूक्रेन सौदी अरब देशयोः समकक्षैः सममपि मन्त्रणां कृतवान्।
केन्द्रीय गृहमन्त्री अमित शाहः ऐषमः को-ऑप् कुम्भ इत्याख्यस्य सम्मेलनस्य शुभारम्भं कृतवान्। सहकारिता मन्त्रालय पक्षतः आयोजितस्य एतस्य अन्ताराष्ट्रिय सम्मेलनस्य उद्देश्यं सहकारितान्दोलनाय नवं दिशाप्रदानमिति अस्ति। लॉस एञ्जेलिस् इत्याख्ये नगरे 28-2000तमे वर्षे समायोक्ष्यमाणस्य प्रसिद्धस्य ओलम्पिक प्रतियोगिताविशेषस्य आयोजकसमित्या प्रतियोगितायाः समयसूची प्रकाशितास्ति। प्रतियोगितायाः उद्घाटनसमारोहः 28-2000तमे वर्षे जुलाई मासस्य 14 दिनाङ्के भविष्यति। तावत् ओलम्पिक प्रतियोगिताविशेषे क्रिकेट् क्रीडा अपि योजितास्ति। संस्कृतज्ञानं प्रति रुचिमन्तं समाजं संस्कृतं पाठयितुं साम्प्रतम् अनेकैः युवभिः अपि सर्वथा प्रयत्नः विधीयते। तावत् सामाजिक सञ्चारवाहिनीनां प्रयोगपुरस्सरं युवभिः क्रियमाणे संस्कृतज्ञानस्य संस्कृतभाषायाः च प्रचारप्रसारविषये आधृतम् आकर्षकं वृत्तं एतत् प्रस्तुमः। भारतम् यत्र अक्षराणि मन्त्ररूपाणि जातानि, यत्र भाषा न केवलं व्यवहारार्थं माध्यमरूपा अपितु साक्षात् जीवनदर्शनम् एव। एतस्यां पुण्यभूमौ सर्वात्मना अन्वितम् अस्ति संस्कृतं, यद्धि अस्ति सांस्कृतिकं, व्यावहारिकं, वैज्ञानिकं च। सम्प्रति यदा समग्रम् अपि विश्वं भारतं प्रति आशान्वितम् अस्ति, एतस्मिन् हि काले दिव्यायाः शाश्वतभाषायाः पुनरुज्जीवनक्रमे कृतसङ्कल्पः अस्ति भारतस्य यशस्वी, मनस्वी, ओजस्वी च प्रधानमन्त्री नरेन्द्र मोदी। अमृतम संस्कृतम मित्र सरसम सरलम वचः, अर्थात हमारी संस्कृत भाषा सरस भी है, सरल भी है। संस्कृतप्रियः असौ यथावसरं संस्कृतसुभाषितानाम् उल्लेखं स्वभाषणेषु करोति। स्वीये मन की बात इत्याख्ये मासिके कार्यक्रमे प्रधानमन्त्रीवर्यः बहुधा संस्कृतविषयिणीं चर्चां कृतवान्। अनतिचिरम् एव च प्रकाशितं गते मन की बात इत्येतस्य कार्यक्रमस्य 27+100तमे अङ्के अपि असौ संस्कृतदृश्यश्रव्यसामग्री निर्मातॄणां यूनां विषये अथ तेषां मनस्सु संस्कृतार्थं समेधमानां रुचिं प्रशंसितवान्। कुटरे यथाकाशे धूलिका छदति वृथा रे त्वं विना स्वर्णम् अमृतं त्वया सहातीतम् अमृतम् आयाहि न याति निशेयम्। गुब्बी चन्द्रो एषः कः रे? एषः विक्रम मम सखा। विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। प्रधानमंत्री नरेंद्र मोदी संस्कृत महत्तां विज्ञापयन् वेदादारभ्य व्यवहार भाषा रूपं यावत् एतस्याः दिव्यभाषायाः उल्लेखं कृतवान्। वेद, उपनिषद, पुराण, शास्त्र, प्राचीन ज्ञान विज्ञान, अध्यात्म और दर्शन, लेकिन एक समय इन सब के साथ साथ संस्कृत बातचीत की भी भाषा थी। उस युग में अध्ययन और शोध संस्कृत में ही किए जाते थे। नाट्य मंचन भी
संस्कृत में होते थे। संस्कृतं भारतीय ज्ञान परम्परायाः वैभवस्य आधारभूतम् अस्ति। विश्वस्मिन्नपि विश्वे अनेकेषु विश्वविद्यालयेषु संस्कृतस्य अध्ययनम् अध्यापनं च जायमानम् अस्ति। भाषाविज्ञानं भवतु, कृत्रिमबुद्धिमत्ता क्षेत्रं वा, सर्वस्मिन्नपि क्षेत्रे प्रत्यक्षतः परोक्षतः च संस्कृतभाषा स्वकं माहात्म्यं प्रकटयति। स्वकीयेषु भाषणेषु प्रधानमन्त्रिवर्यः संस्कृतम् उपयुज्य वस्तुतः संस्कृतगतां सम्पत् पुनरुज्जीवयितुं युवकान् प्रेरयति। परिणामतः च अध्यन्तर्जालं विविधोपक्रमाः संस्कृतभाषायाम् अपि दृश्यन्ते। वस्तुतः राष्ट्रऋषिः असौ मातृभूसेवया सह शास्त्रसेवार्थं नः प्रेरयति। तदीयम् इदं प्रेरणम् अनुसरन्तः संस्कृतं पुनरपि व्यवहारक्रमे प्रयोक्तुं प्रयतामहे इत्येव श्रीकाशी विश्वनाथं प्रार्थयामहे वयम्। गवीषद्विवेदि विहितं वार्तावलीवृत्तं डीडी न्यूज़। संस्कृते सन्निहितं समुत्कृष्टं ज्ञानम् एव भारतं सर्वेभ्यः देशेभ्यः पृथक् करोति। अथ एतस्य एव ससंस्कृतस्य संस्कृतज्ञानस्य च प्रचाराय युवभिः क्रियमाणाः आकर्षकाः प्रयासाः नूनं हि सन्ति श्लाघनीयाः। अस्तु, अद्य वार्तावल्याम् अवलोकयन्तु रोचकं साक्षात्कारविशेषम् एतम्। वार्तावली वीक्षकेभ्यः नमः। अद्य वार्तावल्याः साक्षात्कारक्रमे कश्चन विशिष्टः अतिथिः अस्मत्समक्षं समुपस्थितः, यः तत्र शिक्षाशास्त्रविषये विशेषज्ञत्वं भजते। अतः राष्ट्रपतिशिक्षकपुरस्कारोपलब्धिक्रमे नाम उच्चशिक्षायां संस्कृतशिक्षकः कथं विशिष्टं प्रदर्शनं कर्तुमर्हति, तावत् एतस्यां दिशि अपि तत्र किमपि नवीनम् उद्भावितम्। असौ अस्ति अत्र उपस्थितः प्रोफेसर् नीलाभतिवारिवर्यः। महोदय नमस्कारः। धन्यवादः। मम प्रश्नः तत्र प्रथमः एषः एव, आधुनिकप्रविधीनां प्रयोगद्वारा वस्तुतः नाम संस्कृतशिक्षणस्य तत्र उद्देश्यं यदस्ति तद् इतोपि नाम प्रसृतं भवेत्। एतदर्थं नाम तत्र सर्वकारद्वारा नाम प्रशासनद्वारा अथवा नाम भवादृशैः विशेषज्ञैः किं किं क्रियमाणमस्ति, नाम आधुनिकप्रविधीनां विशिष्य प्रयोगः ते शिक्षकाः कुर्वन्तु। सत्यमेव, इदानीं प्रौद्योगिक्याः युगः अस्ति, प्रविधेः युगः अस्ति। कृत्रिमबुद्धिमत्ता, आर्टिफिशियल् इंटेलिजेंस सर्वत्र चलति। ततः पूर्वं यदि पश्यामः चेत् आभासीयवास्तविकता, वर्चुवल् रियलिटी इत्यस्यापि कालः, संवर्धितवास्तविकता, आग्मेण्टेड् रियलिटी इत्यस्यापि कालः, ब्लॉक चेन टेक्नोलॉजी, एतत् सर्वमपि इदानीं संस्कृतशिक्षणे अपि आगच्छति। अस्माभिः एकः प्रयत्नः कृतः, अनुसन्धान समये एव कृतः, शोधछात्रैः सह मिलित्वा, यत् कथम् इदानीं छात्राः, बालकाः प्रायः कक्षायां यदि वयं तथा रटनं कारयामः तीत अन्ति सीत चेत् इदानीं तथा रुचिः न भवति। प्रायः छात्राः मोबैल् मध्ये क्रीडां तद् बहु तेषां बहव्यः क्रीडाः सन्ति, ते क्रीडन्ति। अतः अस्माभिः क्रीडा एव निर्मिता संस्कृतपाठनाय। धात्वानन्दः इति नाम्ना एका क्रीडा निर्मिता, एंड्रॉइड गेम ऐप् इति। गेम द्वारा से डाउनलोड करोतु, क्रीडा मध्ये एव तस्य सर्वं धातुरूपाणां स्मरणं भवितुम् अर्हति। इदानीं सन्धिनिमित्तं तत्र 18 परियोजनायां तद् क्रीडानिर्माणस्य कार्यं प्रचलति। तदा अन्यद् मया उक्तं वर्चुवल् रियलिटी। वर्चुवल रियलिटी एक बहु उत्तम पद्धति भवति। वयं संस्कृते पाठयामः, प्रायः विद्यालयेषु अपि पाठ्यते, यत् एतद् नगरं वा कश्चन दुर्गः वा, तादृशानां स्थानानां शिक्षणं यदा भवति तदा केवलं चित्रदर्शनेन अथवा शाम्पट्टचित्ररचनया इदानीं तथा युगः नास्ति। छात्रस्य तथा आभासः स्यात् यद् अहं तस्मिन् स्थाने एव अस्मि। तदर्थं वर्चुवल रियलिटी मटेरियल, VR मटेरियल आवश्यकम्। चेत् VR निमित्तं वयं तत् इदानीं निर्माणं कुर्वन्तः।
स्मः। तत् एकं परियोजनारूपेण तत् कार्यमपि प्रचलति। तो अग्रे AI मध्ये अपि कार्यं करणीयमेव अस्ति। तत्रापि संस्कृतक्षेत्रे विश्वविद्यालयेन तत्र अस्माकं विश्वविद्यालयेन तत्र कार्यं क्रियते एव। और टेक्नोलॉजी माध्यमेन संस्कृतशिक्षणं सरलम् एवं रुचिकरम् एवं ग्राह्यम् अपि भवेत् इति। भवान् तु साम्प्रतं केन्द्रीयसंस्कृतविश्वविद्यालयस्य नासिकपरिसरस्य तत्र निदेशकत्वमपि भजते। मन्ये तत्र भवदीयं नेतृत्वम् अवाप्य तत्र शिक्षाशास्त्रस्य विशेषतः प्रसृतिः स्यादेव, परन्तु अन्येषामपि शास्त्राणाम् एवं विधानाम् उपक्रमाणां नाम आधुनिकप्रविधीनामपि उपयोगः अथवा कथञ्चित् तस्य नाम तत्र तस्य परिसरस्य लक्ष्यं नाम उत्कृष्टम् इतोपि भवेत्, तदर्थं किं किं भवता विचिन्त्यमानं क्रियमाणं वा? अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य नासिक परिसरः नूतनतमः परिसरः। अयं परिसरः 14 वा 12 एव परिसरः। इदानीं मुम्बै परिसरः समाप्तः, नासिक परिसरः उद्घाटितः महाराष्ट्रे। चेत् अत्र राष्ट्रीयशिक्षानीतिः यदा आगता, तो राष्ट्रीयशिक्षानीतौ उल्लिखितम् अस्ति तत्र यत् संस्कृतविश्वविद्यालयाः अपि बहुविषयकविश्वविद्यालयरूपेण परिणताः भवेयुः। अब बहुविषयक मल्टीडिसिप्लिनरी अप्रोच स्यात्। इदानीं यथा साहित्यस्य शिक्षणं भवति चेत् छात्राः साहित्यं पठन्ति, लक्षणग्रन्थः लक्ष्यग्रन्थाः वा तथा पठन्ति। अस्माकं चिन्तनं वर्तते नासिक परिसरम् उद्दिश्य, विशिष्य अस्माकं कुलपतिवर्याणां मार्गदर्शनं तथा अस्ति एव, यत् मल्टीडिसिप्लिनरी कोर्सेस् साहित्यं यदा कश्चन पठति संस्कृत साहित्यं सः पठति, तस्य ग्रीक अथवा लेटिन तत्रापि स्यात् अध्ययनं। तो 4 इयर ग्रेजुएशन अस्माभिः साहित्यमध्ये यत् चाल्यते नासिक परिसरे, तत्र संस्कृत साहित्यं ग्रीक अथवा लेटिन साहित्यमपि सः पठति, अनुवादमपि तत्र पठिष्यति, तत्र ट्रान्स्लेशन स्टडीज अपि सः पठिष्यति। इत्युक्ते तत्र व्याकरणं यदि कश्चन पठति चेत् व्याकरणशास्त्रं, लेक्सिकोग्राफी, तत्र लिंग्विस्टिक, कंप्यूटेशनल लिंग्विस्टिक, एतत् सर्वं केवलं ग्रेजुएशन मध्ये एव, स्नातकस्तरे एव व्याकरणशास्त्रे सर्वेषु परिसरेषु नासिक परिसरे एवं। नासिक परिसरः तत्र राष्ट्रीयशिक्षानीतौ यद् उल्लिखितं तस्य विशिष्य प्रयोगनिमित्तं वर्तते। अस्तु, तथा प्रयोगः। यदि कश्चन वेदः पठति चेत् वेदेन सह स इवेंट मैनेजमेंट अपि पठिष्यति। यज्ञः कारणीयः, लक्षचण्डी इति यज्ञः कारणीयः इवेंट अस्ति। सो इवेंट मैनेजमेंट अपि सः जानीयात् विद्वान्। सर्वे तथा विद्वांसः भवन्ति इति न, किन्तु ये तत्र स्नातकोत्तरं वा स्नातकं कुर्वन्ति तेषां वृत्तिः अपि स्यात्। अतः तत्र शास्त्रेण सह कौशलस्य अपि संयोजनं नासिक परिसरे, अतः मल्टीडिसिप्लिनरी। तत्र BSc इन संस्कृत अस्माभिः आरभ्यते। अस्तु, इदानीं तत्र अस्माभिः प्राक्शास्त्रीस्तरे अपि विज्ञानं, गणितं, रसायनशास्त्रं, भौतिकशास्त्रं सर्वं शास्त्रैः सह संयुज्य तत्र आरब्धम्। एकः नूतनः पाठ्यक्रमः नासिक परिसरे अस्माभिः आरब्धः, यत् सिविल सेवा इति एकं क्षेत्रम् अस्ति। यथा लखनऊ परिसरे अपि तद् नासिक परिसरे अपि इदानीम् अस्माभिः आरब्धः द्वितीयः परिसरः, यत्र BA सिविल सर्विसेस्, BA संस्कृत एंड सिविल सर्विसेस्, तथा इदानीं तत्र प्रयोगपक्षः तत्र 1/4 एकड़ भूमि अपि महाराष्ट्रशासनेन दत्ता अस्ति। अतः भव्यं दिव्यं परिसरः। पुनश्च एकः तत्र महत्वपूर्णा योजना तत्रत्य अस्ति, आयुर्वेदविषयः। अस्तु, आयुर्वेदविषये ये BA MS कुर्वन्ति प्रायः आङ्ग्लमाध्यमेन चरकं पठन्ति, सुश्रुतं वा पठन्ति। सर्वम् आयुर्वेदस्य मूलं संस्कृते एव। अतः तस्य तत् एवं नास्ति यत् आङ्ग्लमध्ये पठन्ति चेत् ज्ञातुं न शक्यते, किन्तु यत् मूलतत्त्वं तदर्थं मूलभाषा आवश्यकी। यतो अनुवादः तु केवलम् अनुवादकेन यः अर्थः लिखितः तदेव पठितुं शक्यते। अतः सर्वकारेण 7.5 वर्षीयः कश्चन पाठ्यक्रमः कर्तुम् अनुमति दत्ता। केन्द्रीय संस्कृत विश्वविद्यालय तदर्थम् एजेन्सी अभिकरणरूपेण तत्र कार्यं करिष्यति। आयुर्वेद गुरुकुलम् इति योजना भारत सर्वकारस्य, तत्र अधिसूचना अपि आगता, गजेट् नोटिफिकेशन् अपि तस्य जातमेव अस्ति। तत्र प्रथम आयुर्वेद गुरुकुल नासिक परिसरे भविष्यति। अस्तु, बहु सम्यक्। तर्हि मन्ये तत्र भवदीय वचांसि श्रुत्वा येऽपि संस्कृतप्रियाः ये सन्ति ते, अथवा शिक्षाशास्त्रप्रियाः येऽपि सन्ति ते, नाम सर्वे शिक्षकाः एव नाम ते प्रेरिताः भूत्वा किमपि नूतनं ज्ञातवन्तः स्युः इति अहं भावयामि। तावत् दर्शकपक्षतः अथ नाम वार्तावलीगणपक्षतः च अहम् अत्र भवते
धन्यवादान् समर्पयामि। नमश्च करोमि। धन्यवादः। कदाचित् विस्मृतं विस्मारितं च भारतीयं ज्ञानं संस्कृतं ज्ञानं वा पुनरपि स्वीयं वर्चस्वं स्थापयति इति नूनं हि अस्ति अतीव प्रशंसार्हं प्रेरणाप्रदं च। अस्तु, कार्यक्रमे इतोपि अग्रे सरामः। अथ संस्कृतेन समं रोचकरीत्या सम्बद्धां संस्कृतसङ्गीतनिर्झरीं प्रस्तुमः। कर्णप्रियां ससंगीतं शिवस्तुतिं श्रुत्वा गानरसे निमग्नाः वीक्षकाः वार्तावली कार्यक्रमाय निर्धारितः कालः साम्प्रतं कार्यक्रमस्य समापनावधिं संकेतयति। कार्यक्रमे अद्य प्रसारिताः विषयाः संस्कृतस्य समुत्कर्षाय विधीयमानाः प्रयासाः वा कथं भवद्भिः अवलोक्यन्ते? सममेव वार्तावल्याः कः प्रभागः भवतां कृते सहायकः रोचकः वा इत्यादिषु विषयेषु स्वीयाः प्रतिक्रियाः अधो लिखितेषु संकेतस्थलेषु अवश्यं प्रेषयन्तु। एतेन सममेव साम्प्रतम् अग्रिमाङ्कसज्जतायै अनुज्ञापयन्तु अस्मान्। तावत् संस्कृतं पठन्तु, आधुनिकाः भवन्तु। नमो नमः। निरालंबो